अतिबुद्धिः। परमेश्वरस्य पुत्रः परशुरामः यद्यपि बुद्धिमान् आसीत् तथापि विद्याभ्यासे आसक्तः न आसीत्। अहं बुद्धिमान् अस्मि, अतः विद्याभ्यासस्य आवश्यकता नास्ति मम, चिन्तयति स्म सः। कदाचित् परशुरामः ग्रामे अटित्वा समयं व्यर्थतया यापयित्वा गृहं प्रत्यागतः। तदा तस्य प्रवृत्तिं खण्डयित्वा परमेश्वरः खेदेन उक्तवान्, विद्याभ्यासं विना भवान् कथं जीवेत् इति न ज्ञायते इति। किं मम निन्दनेन? भवतः यावत् बुद्धिमत्ता ततोऽपि अधिका अस्ति मम। सर्वदा अपि पुत्राः पितुः अपेक्षया अधिकबुद्धिमन्तः भवन्ति इति उक्तवान् परशुरामः। कथं तत्? इति कुतूहलेन पृष्टवान् परमेश्वरः। पुत्राणाम् एव बुद्धिमत्ता अधिका इति यदि अहं सयुक्तितं निरूपयेयं तर्हि भवता पुनः कदापि अहं न निन्दनीयः। एतत् अनुमन्यते वा भवता? इति पृष्टवान् परशुरामः। भवतु, निरूपयतु तावत् इति उक्तवान् परमेश्वरः। मेघदूतकाव्यं कः विरचितवान् इति पृष्टवान् परशुरामः। महाकविः कालिदासः इति उत्तरं दत्तवान् परमेश्वरः। रघुवंशमहाकाव्यं कः लिखितवान् इति पुनः पृष्टवान् परशुरामः। कालिदासः एव इति उक्तवान् परमेश्वरः। कुमारसम्भवं कः विरचितवान् इति पृष्टवान् परशुरामः। कालिदासः एव इति उत्तरं दत्तवान् परमेश्वरः। तदा परशुरामः हसन्, पश्यतु, सर्वाणि श्रेष्ठकाव्यानि कालिदासः एव विरचितवान्, तस्य पिता एकम् अपि न लिखितवान्, अतः सिद्धं यत् पुत्रः एव श्रेष्ठः इति उक्त्वा ततः निर्गतवान्। पुत्रस्य अतिबुद्धिमत्तायाः निमित्तं हसनीयम् उत रोदनीयम् इति अजानन् मौनम् आश्रितवान् परमेश्वरः।